ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं नाम। दक्षो विरिञ्च तनयोऽथ मनोस्तनूजा लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश दधौ पितृषु स्वदाञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं। यज्जन्मनि प्रमुदिताः क्रतुतूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः। पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासीः। शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगाय मार्रम्। कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्ष विशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाज। भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन्त्विकजुषध्वमिति ब्रुवाणः। त्वं विस्मयेन परितः सुभतामथैषां परादर्शयस्व परिचारक कातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्वासिका परिमलैः किल मोघमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वं स्वर्वासिगर्वशमनी पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्ण तनुस्त्वमेव। दक्षस्तु धातुरतिलालयनालनया रजोन्धोः नाट्य। दक्षस्तु धातुरतिलालनया रजोन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येनौ व्यरुन्धस भवन्तनु मेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्। क्रुद्रेशमर्दितमखः स तु कृत्तशीर्षः देवप्रसादितहरादतलब्धजीवः। त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।